अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। ऐतरेयोपनिषदि गोपालानन्दस्वामी विरचितं सुबोधिनी भाष्यम् आत्मषट्कप्रकरणं तत्र प्रथमः खण्डः आत्मा वा इदमेक एव अग्र आसीत् इत्यादि रूपेण आय मंत्रः। तत्र मंगलपद्यं वस्तुतः अत्र पृथक् रूपेण नास्ति, पूर्वतनमेव अत्रापि अनुसन्धेयम्। यः सर्वज्ञः सर्वविद् यस्यैष महिमा भुवि तन्नमामि घनश्यामम् अक्षरात् परतः परम्। मंत्रः आत्मा वा इदमेक एवात्र आसीत् नान्यत् किञ्चनमिषत् स ईक्षदलोकान् सृजाति स इमान् लोकान् सृजत। आत्मा वा इदमेक एव अग्र आसीत्। अग्रे इदमात्मा एक एव आसीत्। आत्मा वा इदमेक एव अग्र आसीत् इत्यस्ति। वस्तुतः आत्मा अयमात्मा इति स्यात्। श्रौतप्रयोगः, छान्दसप्रयोगः अथवा इदमिति सामान्यवाचकशब्देन उक्तम् इत्येवं रूपेण ग्राह्यम्। अयमित्ये अभिप्राये एव इदम् इत्येवं रूपेण प्रयोगः। अग्रे आदौ इत्यर्थः। कस्य आदौ? सृष्टेः आदौ। व्याख्यानं कृत्वा दर्शयन्ति। सृष्टेः प्राक् आसीत्। ननु व्याहृतम् इदं सृज्यं सृष्टेः प्राक् आसीत्। आसीत् किमासीत्? इदमासीत्। इदम् एकमेव आसीत् इत्येवं। सृष्टेः प्राक् इदमासीत्। नैतत् एवं नासीत् किन्तु आत्मा आसीत्। अग्रे इदमासीत् नाम इदं जगत् आसीत्। तत्तु समीचीनं न भवति। जगदेव प्रथमं वा? न, जगत्तु कार्यं। कार्यं तु कारणेन विना न भवति। अतः किमपि तस्मात् पूर्वं स्यादेव। अतः यत् इदं पुरतः दृश्यमानं प्रत्यक्षभूतं जगत् वर्तते, सृष्टिस्थित्यादिरूपेण परिदृश्यमानं सृज्यं स्थिरम् इति भाति। एवं रूपेण विद्यमानम् इदं जगत् न आसीत्। एवं तु नैतत्, एवं नासीत्। तर्हि किमासीत्? आत्मा आसीत्। इदम् अग्रे नासीत्, अपि तु आत्मा आसीत्। आप्नोति इति आत्मा, व्याप्नोति इति आत्मा। आप्नोति व्याप्नोति च। एषः आत्मा आप्नोति, एषः आत्मा व्याप्य तिष्ठति, व्याप्नोति।
आपलव्याप्तौ सर्वत्र व्याप्य तिष्ठति आल परवेटेड सर्वत्रापि अणु रेणु तृण काष्ठादिष्वपि सर्वत्रापि व्याप्य वर्तते इदम् अविद्यमानं किंचिदपि स्थलं नास्ति तत्तादृशरूपेण व्याप्य भवति अतः विभु यथा आकाशं व्याप्य वर्तते तथा अयमात्मा व्याप्य वर्तते तथैव इति न ततोपि अधिकरूपेण नाम कोऽर्थः यथा आकाशं व्याप्य वर्तते तथा अयमात्मा आकाशेऽपि व्याप्य वर्तते आकाशात् बहिरपि व्याप्य वर्तते अणौ अपि अन्तः प्रविश्य स्थित्वा व्याप्य वर्तते यस्य अन्तः एव नास्ति अणोः तदन्तः अपि अस्ति एवं रूपेण व्याप्य विद्यमानः अयम् आत्मा स च आत्मा अग्रे आसीत् इदं जगत् नासीत् सर्वात्मना आधारतया नियंत्रितया शेषितया च अयमासीत् कथमासीत् अयमात्मा व्याप्य विद्यमानः आसीत् व्याप्तिः कीदृशी इति चेत् केवलं सर्वत्र विभुरूपेण व्याप्य विद्यमानत्वम् आकाशवत् इत्येव न आकाशत्वं व्याप्य वर्तते परन्तु सर्वं नियन्त्रणं करोति वा न करोति एष तु नियन्ता भवति न केवलं नियन्ता आधारोऽपि भवति एषः नास्ति चेत् सः स्थातुमपि न शक्नोति एषः नास्ति चेत् आकाशमपि सृष्टं न भवति अतः अयमात्मा नियन्त्रितयापि अस्ति आधारतयापि अस्ति ज्ञायते नियन्त्रितया आधारतया अस्ति अतः सर्वेषां एष एव स्वामी अतः स्वामित्वेन रूपेण शेषिरूपेण वर्तते नाम कोऽर्थः एतस्मात् भिन्नं निखिलं जगत् शेषं कस्य शेषं तस्य शेषम् आत्मनः शेषं सः आत्मा कः स्यात् परमात्मा अतः अग्रे इदं नासीत् जगन्नासीत् अपि तु आत्मा आसीत् परमात्मा आसीत् यद् व्याप्यतया विद्यमानः परमात्मा सर्वस्य नियंतृत्वेन आधारत्वेन एवञ्च शेषित्वेन च विद्यमानः आत्मा आसीत् तो इदं सृज्यं तर्हि जगत् अनन्तरं तस्मात् आगतम् इत्येव खलु भवेत् अतः आक्षेपं दर्शयित्वा वदति ननु सृज्यं चेत् आत्मनो अन्यत् इदम् आत्मा आसीत् इति व्याहृतम् यदि अनन्यत् इदानीमपि आत्मैवेति अग्रे आत्मा आसीत् इत्येता इत्यप्यपेतार्थम् अविशेषात् न एक एव आत्मा आसीत् नामरूपविभागरहितः आत्मा आसीत् इदम् इति चेत् जगत् तर्हि जगत् किं भवति आत्मा एक एव अग्रे आसीत् चेत् इदं सर्वं तस्मात् सृज्यं सृष्टुं योग्यम् इति खलु भवति इदं सर्वं सृज्यं किं तत् इदं सर्वम् आत्मनः अन्यत् यद्यद् वर्तते जगतीतले निखिलमपि चेतनाचेतनरूपं सर्वमपि इदम् अन्यत् जगत् आत्मनः अन्यत् सर्वमपि सृज्यम्
तर्हि आत्मा इत्यस्ति खलु सर्वं जगत् इति चेत् तत्र जीवात्मापि भवति सः सृज्यो वा इदं जगत् इति चेत् तत्र चेतनम् अचेतनम् उभयमपि भवति तर्हि पूर्वं नासीदेव इदानीं सृष्टमभूत् इति चेत् तस्मात् कथं सृष्टम् एतत् अविद्यमानमेव सृष्टमित्येवं खलु भवति चेत् इदमपि जगत् यत् पुरतः दृश्यमानं वर्तते चेतनाचेतनात्मकं तदपि एतस्मिन् आसीत् अतः एतत् सर्जनं करोति कारणे अविद्यमानं कदापि कार्यरूपेण न भवति तिलरूपेण वर्तते चेदेव तत् तैलं भवति तत् तैलं तु तिले आसीदेव विद्यमानत्वादेव बहिरायाति एवम् इदं जगत् यत् परिदृश्यमानं वर्तते तत् पूर्वमेव तस्मिन् आसीत् कथमासीत् कारणरूपेण आसीत् कारणरूपेण आसीत् इत्यस्य कोऽर्थः सूक्ष्मरूपेण आसीत् इत्यर्थः सूक्ष्मरूपेण कथं भवति यत् परमपुरुषे लीनं भवति कार्यावस्थायां विस्तृतं भवति नाम नाम्ना रूपेण च विभाग अनर्हरूपेण आसीत् परमपुरुषे एव आसीत् सूक्ष्मरूपेण आसीत् कारणरूपेण आसीत् अस्य अयम् इदं नाम इदं रूपम् इति विज्ञातं नासीत् यदा सृष्टिः तदानीं परमपुरुषः स्वस्मिन्नेव विद्यमानं जीवतत्त्वं स्वस्मिन्नेव विद्यमानम् अचेतनतत्त्वं विस्तारितवान् नाम रूप विभाग अर्हं कृतवान् स्थूल जगद्रूपेण कृतवान् अतः स्पष्टयति अत्र यदि अनन्यत् इदानीमपि आत्मैव इति अग्रे आत्मा आसीत् इति अपेतार्थम् अग्रे आत्मा इति अपेतार्थम् अतः न किं तर्हि एक एव आत्मा आसीत् एक एव आत्मा आसीत् एक एव आसीत् एतत् किमपि नासीत् एतत् किमपि कुत्र आसीत् एतस्मिन् आसीत् कथमासीत् नामरूपविभागरहितः आत्मा आसीत् स्पष्टे आत्मा आसीत् नामरूपविभागरहितः आत्मा आसीत् ननु अविकारिणोऽस्य नामरूपान्वययोगात् नामरूपापन्नम् इदं तद्रहितः आत्मा आसीत् इत्यनुपपन्नम् परमपुरुषः परं ब्रह्म तत्तु तस्य तु विकारो नास्ति जगतः एव विकारः तत् पूर्वम् आसीत् इदानीं प्रपञ्चरूपेण दृश्यते तर्हि एतस्यैव विकारः प्रपञ्चः इति चेत् तदानीम् अविकारी सः तस्यैव विकारः इति खलु भवति अतः वदति अविकारिणः अस्य नामरूपविभागात् पश्यतु नामरूप अन्वयविभागात् नामरूपापन्नं तत् इति खलु भवति सृष्टिवस्थायां नामरूपापन्नं सृष्टेः प्राक् नामरूपरहितं तद्रहितम् इति खलु भवति एवञ्चेत् तस्य अविकारस्य विकारित्वम् आगतं खलु इति पुनः आक्षेपः स्यात् अतः स्पष्टयन्ति एक एव अविकारिणोऽस्य नामरूपान्वययोगात् नामरूपापन्नम् इदं तद्रहितः आत्मा आसीत् इति कथम् उच्यते नामरूपापन्नं चेत् नामरूपाभ्यां रहितमिति कथं भवति चेत् नैतत् अविकारिणोऽपि अस्य सत्यम्
एषः परमपुरुषः अविकारी निर्विकारी, तस्मिन् विकारो नास्ति। विकारस्तु अस्मासु एव, विकारस्तु जगतीतले एव। अत्र भौतिकविकारः भवति, ज्ञाने ज्ञानसङ्कोचविकासरूपविकारः भवति आत्मनि, जीवात्मनि। परन्तु परमपुरुषः अविकारी। मेरा संबंध से भी उसमें विकार नहीं होगा, प्रपंच संबंध से भी विकार उसमें नहीं होगा। मुझे प्रपंच संबंध से विकार होगा, क्योंकि मेरा ज्ञान में संकोच विकास हो जाएगा। आज पैसा चाहूँगा, उसके पीछे पड़ जाऊँगा, है ना। प्रकृति में बहुत है, जिस किसी के पीछे पड़ जाएंगे। किसी को भूमि चाहिए, किसी को पैसा चाहिए, किसी को भोग चाहिए, है ना। अस्मासु विकारः जायते, परन्तु अस्मदन्तर्यामी यः परमपुरुषः परमात्मा शरीरी कारणं वर्तते, तस्मिन् विकारो न भवति। अतः स तु निर्विकारी एव तिष्ठति, तदुपपादनीयम्। अतः वक्ति अत्र नैतद् अविकारिणोऽपि अस्य अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी इति नामरूपान्वयो हि श्रुतः। श्रुतिरेव स्पष्टयति। अविकारी एषः परमपुरुषः परमात्मा, तस्मिन् विकारो न जायते। शुद्धः सः, स्फटिकसङ्काशः सः। सः यद्यपि शुद्धः तथापि अस्मदुपरि कृपाविशेषेण अस्माभिः सहैव प्रविश्य अनेन जीवेन आत्मना अनुप्रविश्य। यदा एकस्य घटस्य निर्माणं करोति कुलालः, तदानीं घटे तस्मिन् तेन जीवेन सह तत्र प्रवेशं करोति। यदा एकस्य पुरुषस्य सृष्टिः मातृगर्भात् भवति, तदानीं तस्मिन्नपि परमपुरुषः तेन जीवेन सह प्रवेशं करोति। प्रवेशं न करोति, अनुप्रवेशं करोति, अनुसृत्य प्रविशति। ये इस जीव को अनुसरण करके उसमें अंदर घुसते हैं। किमर्थम? एतं नियंत्रणं कर्तुं, क्योंकि ये कंट्रोल में नहीं आता है। एतं नियंत्रितुं नाम एतस्य कृते सच्चा मार्ग दिखाने के लिए। तदीय कर्मानुगुणं, तदीय पूर्वकृत कर्मानुगुणं तत्कृते फलभोगादिकम् अशयितुं भोजयितुं सः परमपुरुषः तेन सहैव प्रविशति। नहीं तो वह उच्छृंखल हो जाएगा। प्रत्येकस्मिन्नपि एतस्मिन्निति तु दृष्टान्तरूपेण उक्तं। भवत्सोऽपि तथैव, एतस्मिन्नपि तथैव। एतन् मोबैल् यन्त्रेपि एवमेव घटपटादिषु स्तम्भादिषु तरुगुल्मादिषु सर्वत्रापि तत्तज्जीवेन सह। कुत्रचित् तु सुषुप्तरूपेण जीवः भवति केचन सालों तक, कोमा में बने रहते हैं ना, वैसा। तदीय कर्म भोगार्थम तस्मिन् प्रविश्य सः परमपुरुषः व्याप्य वर्तते, अंतर्यामिरूपेण भवति। तर्हि विकारः कुत्र? तज्जीवे, एतस्मिन् तु नास्ति। स तु स्वयम् अनश्नन्यो अभिचाकशीति। कर्म फलम् अनश्नन्नेव, किञ्चिदपि कर्म फलस्य
संस्पर्शमपि न प्राप्नोति तथा सः परमपुरुषः अन्तर्यामिरूपेण तत्रैव भूत्वा निर्विकारः सन् निर्विकारः भवति तेन सह कोऽपि तत्कृते स्पर्शो नास्ति वा चेत् स्पर्शो नास्ति परन्तु यत्र गच्छति तत्र तद्रूप एव भवति तदनुप्रविश्य सच्चत्यच्चाभवत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च विज्ञानञ्च विज्ञानञ्च सत्यञ्च सतञ्च सत्यमभवत् एतस्मिन् प्रविशति एतस्मिन् एतद्रूप एव अवतिष्ठते एतस्मिन् प्रविशति एतस्मिन् एतद्रूप एव अवतिष्ठते घटपटादिषु तरुगुल्मादिषु प्राण्यादिषु चतुष्पात्सु अपि प्रविश्य तत्तद्रूपेणैव अवतिष्ठते परन्तु तद्रूपगत विकारादयः एतस्मिन् न भवन्ति न स्पृशति एवं रूपेण अवतिष्ठते सः परमपुरुषः स्वतनुभूत चिदचिद्द्वारा हि तद्योग तदभावौ कालभेदेन तस्मिन् घटते तत्तनुभूत चिदचिद्द्वारा तस्य तनुः शरीरं चिद्द्वारा अचिद्द्वारा चिदपि शरीरम् अचिदपि शरीरं ज्ञायते तद्वारा एव तस्य कृते तस्य योगः चिद्योगः अचिद्योगः चिद्योगो भवति चिद्गतदोषाः स्पृष्टाः न भवन्ति अचिद्योगो भवति अचिद्गतदोषाः स्पृष्टाः न भवन्ति कथम् इति चेत् तस्कृते दृष्टान्तं वदति एतस्मिन् शरीरे जीवः भवति परन्तु शरीरस्य कृते बाल्ययौवनसुषुप्त्यादिकं भवति आत्मनः भवति वा न भवति तद्वत् शरीरगतविकाराः जीवे यथा न भवन्ति तथा जगद्रूप शरीरगताः विकाराः चिद्गताः विकाराः वा भवेत् अचिद्गताः विकाराः वा भवेत् भवेयुः एतस्मिन् परमपुरुषे न भवन्ति अतः अविकारित्वमपि रक्षितं भवति स्वतनुभूतचिदचिद्द्वारा हि तद्योगतदभावौ कालभेदेन तस्मिन् घटते एक एव इत्यवधारणार्थं विशदयति नान्यत्किञ्चन विशते एक एव अग्रे आसीत् अन्यत् किमपि नासीत् एक एव इति अवधारणमस्ति खलु अवधारणं स्पष्टयति अन्यत् किञ्चिदपि न मिषत् थोड़ा भी नहीं एक अणु भी नहीं किमपि नासीत् नान्यत् किञ्चित् मिषत् मिषत् इति चेत् निमिषत् उन्मिषन् निमिषद्वा किमपि नासीत् किञ्चित् कालोपि नासीत् इत्यर्थः कालस्य लघुपरिमाणरूपेण विद्यमानमपि किमपि नासीत् सर्वोऽपि तस्मात् सृष्टः एव कालोऽपि तत्र प्रभुः न स एव प्रभुः तस्मादेव सृष्टः अपि कालम् अयं कालः अपि नान्यत् किञ्चन मिषत् किमपि नासीत् क्रियाग्रहणं नामरूपयोः उपलक्षकम् क्रिया नान्यत् किञ्चित् किञ्चित् उन्मिषन् निमिषदपि किमपि नासीत् इत्युक्तं खलु अतः तत्र नान्यत् किञ्चन मिषत्
किमपि नासीत् उन्मेषादिक्रियापि नासीत् इति चेत् कोऽर्थः किमपि नाम क्रिया अपि नासीत् इति चेत् नाम आसीत् वा रूपं न आसीत् वा इति चेत् तदपि न नामापि नासीत् रूपमपि नासीत् सर्वं एष एव अयच्छत् कस्य कृते जीवस्य कृते एवञ्च अचेतनस्य कृते अपि इदमेतस्य नाम इदमेतस्य रूपम् एतादृशम् इत्येवं रूपेण परमपुरुषः एव अयच्छत् नामरूपविकारावन्नं किमपि नासीत् नामविकारेण वा रूपविकारेण वा नाम नामसहितत्वेन रूपेण वा रूपसहितत्वेन रूपेण वा इदमेतद्रूपम् इत्येवं रूपेण वा किमपि नासीत् सर्वं निर्विकारं निर्नामम् आसीत् एकमेव आसीत् ऐक्यं प्राप्तमासीत् परब्रह्मस्वरूपमेव आसीत् तस्मिन्नेव लीनमासीत् इत्यर्थः तद्विना अन्यत् किमपि न तस्मिन् इदं विशिष्टम् इति तु वक्तुं शक्यते यतोहि कार्यः जगत् पश्यामः चेत् जगति चेतनम् अचेतनं दृश्यते तर्हि चेतनम् अचेतनं पूर्वम् आसीत् कस्मिन् आसीत् तस्मिन् आसीत् कस्मिन् आसीत् ब्रह्मणि आसीत् एकतापन्नरूपेण आसीत् नामरूपविभाग अनर्हमासीत् अतः तत्परं ब्रह्म एकमेव विशिष्टम् एकं तत् अद्वैतम् एकं न भवितुमर्हति विशिष्टम् एकं तत् तदानीमेव विशिष्टस्य विस्तृतस्य एतादृशस्य प्रपञ्चस्य तत्कार्यरूपेण तस्य विस्ताररूपेण वयम् अवगन्तुं शक्नुमः अतः स्पष्टयति असदिति निर्देशात् नासीदिति सौगतशून्यवादः आसीत् इति निर्देशात् आसीत् इति अस्ति खलु किमासीत् एकमेव आसीत् अद्वितीयमासीत् तर्हि किमपि नासीत् इति वक्तुं न शक्यते किमपि नासीत् इति कः वदति शून्यवादी वदति शून्यवादी वदति सौगतः वदति शून्यवादी वदति नाम जैनाः वदन्ति एवञ्च बौद्धाः वदन्ति तत्तादृशशून्यवादः निरस्तः आसीदिति निर्देशात् नासीदिति सौगतः वादः सौगतः किं वदन्ति असदिति आसीदिति वदन्ति शून्यवादिनः बौद्धाः किं वदन्ति शून्यमासीदिति वदन्ति असत् इत्याकारकमपि न शून्यमपि न यतोहि पूर्वम् एकमेव अग्रे आसीत् इत्यस्ति आसीदिति विद्यमानत्वात् असत्तत्वम् इत्येवं रूपेण उच्यमानं सौगतदर्शनमपि निरस्तम् एवं शून्यम् इत्येवं रूपेण उच्यमानं कस्य दर्शनं बौद्धदर्शनमपि निरस्तं भवति इदमग्रे आसीत् इति निर्देशात् अग्रे आसीत् इति निर्देशात् कार्यस्य सर्वात्मना प्राग् असत्तावादः काणादः पूर्वम् आत्मा यद् कार्यस्य सर्वात्मना प्राक् असत्तावादः कस्य वादः अयं कार्यं मिथ्याकारकं कारणात् प्राक् न भवति इति वदन्ति के काणादाः नैयायिकाः कार्यं कारणे नास्ति इति वदन्ति अत एव कार्यः नूतनः कारणं यद्वर्तते तस्मिन् कार्यं न भवति
कार्यं भवति चेत् कारणे नाम मृत्तिकायां घटः अस्ति चेत् मृत्तिकातः जलमानयन्तु शक्यते वा? न भवति। कार्यादेव भवति, घटादेव भवति। अतः कारणं कार्यं मिथ्याकारकं कार्ये न वर्तते इति तेषां वादः। परन्तु कापिलाः सांख्याः वेदान्त अनुगुणाः इति किं वदति? कारणं मिथ्याकारकं कार्यं मिथ्याकारकं कारणे वर्तते एव सत्कार्यवादः। कार्यं कारणे सत् विद्यते। कैसे? तिलतैलवत् दारुवह्निवत्। तिले तैलमस्ति, अतः यदा तस्य भर्जनं भवति तदानीं तु तत्र तस्मात् उत्पन्नं भवति। न वर्तते चेत् भवति वा? न भवति। सिकता मृत्तिका तत् स्थापयन्तु भवति वा? न भवति। कुतः? सिकतायां तैलं नास्ति। कियद्वा तस्य घर्षणं कुर्वन्तु भवति वा? न भवति। तिलस्य घर्षणेन तैलम् उत्पद्यते। कुतः? तिले तैलं वर्तते। एवं जगतीतले एतादृशचित्रविचित्ररूपेण विद्यमानप्रपञ्चः परिदृश्यमानः सः सर्वमपि कारणे स्यादेव। नास्ति चेत् कथं सृष्टं भवति? आपका मन में पूर्व में अच्छी तरह से एक विषय अच्छी तरह से बैठा ही नहीं है तो आप चित्र रूप में भी बाहर नहीं ला सकते क्या? एकं चित्रमपि चित्रकारस्य अन्तः विद्यमानमेव बहिराविष्कृतं भवति। तादृशविचित्रप्रपञ्चः तस्य स्रष्टा कश्चित् भवेदेव, तदन्तः अस्त्येव, अत एव सृष्टो भवति। अतः चेतनापि तस्मिन्नस्ति, अचेतनोपि तस्मिन्नस्ति। अतः चेतनाचेतनात्मकः प्रपञ्चः सृष्टो भवति। कस्मिन्नस्ति? ब्रह्मणि वर्तते, सूक्ष्मे ब्रह्मणि वर्तते। कथं वर्तते? सूक्ष्मरूपेण वर्तते। नामरूपविभाग अनर्हं वर्तते। यदा सृष्टिः तदानीं एतस्य कृते एतन्नाम, एतस्य कृते इदं रूपम् इत्येवं रूपेण आकारो भवति। अतः विद्यमानमेव जायते। आसीत् इत्युक्तं खलु। इदमेक एव अग्रे आसीत् इत्येवं रूपेण उक्तत्वात् स्पष्टयति। सर्वात्मना प्राक् योऽयम् असत्तावादः वर्तते, सर्वात्मना नास्त्येव कारणे, कारणमित्याकारकं कार्यं मिथ्याकारकं कारणे इत्याकारकः यः कारणवादः वर्तते काणादानः, सोऽपि निरस्तः। पूर्वम् आत्मा आसीत् इति निर्देशात् प्रधान उपादान जगद्वादः कापिलश्च व्यावर्तितः। आसीत् इत्यस्ति खलु, आत्मा आसीत्, आसीत् इति निश्चयेन उच्यते। निश्चयेन उच्यते चेत् कोऽर्थः? तदस्त्येव इत्यर्थः। एते किं वदन्ति? कारणं पश्यति खलु, अतः कारणं, कार्यं पश्यति खलु, अतः कारणं स्यात्। तत् कथं निश्चीयते इति चेत् आनुमानिकम्, अनुमानगम्यमिदम्। अनुमानगम्यं किं तत् इति चेत् प्रकृतिः। प्रकृतिकारणवादं वदन्ति ते। कारणमासीत्, किं कारणमासीत् इति चेत् प्रकृतिरूपकारणमासीत्। नाम कोऽर्थः? कर्ता अपरः कोऽपि नास्ति, प्रकृतिरेव इति प्रकृतिकारणवादं ये वदन्ति खलु, आनुमानिकं वदन्ति खलु, अनुमानगम्यं प्रधानं तदेव कारणं, न ब्रह्म कारणं।
परं ब्रह्म कारणं नास्ति, अपि तु किं कारणं? प्रधानं कारणं, प्रकृतिः कारणम् इत्येवं रूपेण कापिलाः सत्कार्यवादम् अङ्गीकुर्वन्ति, परन्तु सत् किम् इति चेत् प्रधानं प्रकृतिः इति वदन्ति। अतः तादृशप्रकृतिकारणवादः अपि व्यावर्तितः भवति। कुतः? आत्मा आसीत् इत्युक्ते। किमासीत्? आत्मा आसीत् इत्युच्यते, तु प्रधानमासीत् इत्युच्यते, केवलमासीत् इत्यपि नोच्यते। अग्रे आत्मा आसीत् इत्युक्त्या केवलं प्रकृतिः आसीत् इत्येवं रूपेण उच्यमानः यः वादः वर्तते तेषां कापिलानां सांख्यानां सोऽपि वादः निरस्कृतः, दूरीकृतः भवति, व्यावर्तितः भवति इत्यर्थः। यदिह वृत्तवर्तिष्यमाणयोः संगतिमुपपादयता निर्विशेषद्वितीय नित्यविज्ञानवादिना मुमुक्षोः अविदुषः विदुषश्च पारिव्राज्य एव अधिकारः इति समर्थयितुं पराक्रान्तं तदेतत् तदभिमत नित्यविज्ञानवादस्य उपनिषदि नावकाशः इत्यन्यस्य निरूपणादेव अपहतप्रायमिति नेह तन्निरसनप्रकाशः प्रयासः पृथगपेक्ष्यते। यदिह वृत्तवर्तिष्यमाणयोः संगतिमुपपादयता, किमपि पूर्वम् आसीत् इत्येतत्तु स्पष्टम्। आत्मा वा इदमेक एव अग्रे आसीत्, आत्मा एव परमात्मा एव अग्रे आसीत्, अन्यत् किञ्चन न, किञ्चन मिषत् किञ्चिदपि तत्र पूर्वं नासीत् इत्युक्तं खलु। तदानीं तदन्यत् किञ्चन न इत्युक्तम् आत्मा एव आसीत् इत्युच्यते। अतः आत्मा एव इत्युक्तत्वात् आत्मभिन्नं किमपि न, अतः तत् सः आत्मा निर्विशेषः आत्मा आसीत् इति खलु भवेत्। विज्ञानस्वरूपः आत्मा एक एव आसीत्, ज्ञानस्वरूपरूपेण विद्यमानं तत् निर्विशेषं चिन्मात्रम् एकमेव ब्रह्म आसीत् इति भवति खलु इति कदाचित् पुनरपि संशयः जागृयात्। अतः तत् स्पष्टयितुम् अत्र उपपादयति। निर्विशेष द्वितीय न अद्वितीय नित्यविज्ञानवादी ये वर्तन्ते ते किं वदन्ति? आत्मा आसीत्, परन्तु स च आत्मा परमात्मा एव। स च परमात्मा कीदृशः इति चेत् निर्विशेषः परमात्मा। स च आत्मा कीदृशः इति चेत् नित्यविज्ञानस्वरूपः, केवलज्ञानस्वरूपः आत्मा, नित्यविज्ञानस्वरूपः इत्येवं रूपेण उच्यमानः यः पक्षः भवति खलु, सः भवितुमर्हति इति मुमुक्षोः अविदुषः विदुषश्च पारिव्राज्य एव अधिकारः इति समर्थयितुं पराक्रान्तं तदेतत् तदभिमत नित्यविज्ञानवादस्य उपनिषदि नावकाशः। अत्र तत्तादृशस्य वादस्य नाम नित्यविज्ञानवादस्य स च केवलः आत्मा ज्ञानस्वरूपः निर्विशेष चिन्मात्रस्वरूपः इत्याकारकस्य वादस्य उपनिषदि अवकाशः नास्ति। कुतः? स च आत्मा तत्तादृशगुणगणविशिष्टः इत्यादिरूपेण बहुत्र उपनिषत्सु उपपाद्यते। स च कारणम् इत्येवं रूपेण उच्यते चेत् जगत् कारणत्वं तु आगतमेव, तर्हि निर्विशेषं कथमभूत्?
एक एव अग्रे आसीदित्येवं रूपेण उच्यते अग्रवर्तित्वरूपेण गुणविशेषः तस्मिन् अस्ति इति चेत् तद् निर्विशेषं कथमभूत्? यदि अग्रवर्तित्वम् अन्येष्वपि अस्ति वा, अन्येष्वपि अस्ति इति चेत् तर्हि एकमेव अग्रे आसीत् इत्येतदपि पुनः भग्नं भवति। अतः कारणत्वम्, अग्रवर्तित्वं, पूर्ववर्तित्वं, सर्वान्तर्यामित्वं, अनुप्रविश्य विद्यमानत्वम् इत्यादिरूपेण अनेके विशेषाः तस्मिन् आत्मनि परमात्मनि वर्तत एव इति उपनिषत्सु सर्वत्रापि व्याप्य उपपादितरीत्या प्रसिद्धत्वात् निर्विशेषं चिन्मात्रम् एकमेव अग्रे आसीदित्येवं रूपेण उच्यमान निर्विशेषवादः अपि परास्तः भवति, दूरीकृतः भवति। अतः तदत्र उपपादनीयमेव न। अतः स्पष्टयति तदेतत् अभिमत नित्यविज्ञानवादस्य उपनिषदि न अवकाशः इति अन्यत्र निरूपणादेव तत् अपहतप्रायमिति। तत् अन्यत्र सर्वत्रापि निरूपितमेव। अतः स च पक्षः पूर्णरूपेण निरस्तप्रायमेव, दूरीकृतमेव इति इह तस्य निरसनप्रयासः न क्रियते। नाम अत्र पुनः तदुपादाय तदपि निरस्यते इत्येवं रूपेण उच्यमानं न भवति। आत्मा वा इदमेक एव अग्र आसीदित्यनेन सौगतपक्षरीत्या उच्यमान असद्वादः दूरीकृतो भवति। एवं बौद्धपक्षरीत्या उच्यमान शून्यवादः अपि निरस्तो भवति। एवं कपिलैः उच्यमान प्रकृतिकारणवादः अपि निरस्तो भवति। आत्मा एव इत्येवं रूपेण उच्यमानत्वात् उक्तत्वात् कारणाद् आसीदित्युक्तत्वात् एकमेव आसीदित्युक्तत्वात् आत्मा आसीदित्युक्तत्वात् कारणे कार्यम् इत्याकारकं न भवति सर्वथा विद्यमानत्ववादः यो वर्तते सोऽपि दूरीकृतः भवति कारणादपक्षः। तर्हि अद्वैतपक्षोऽस्ति खलु निर्विशेषचिन्मात्रम् इत्येवं रूपेण तस्य तु अत्र अवकाशः एव नास्ति। किमर्थमिति चेत् उपनिषदि एव अन्यत्र स्पष्टरूपेण इदं यत् आत्मतत्त्वं वर्तते परमात्मतत्त्वं कारणरूपेण विद्यमानं वर्तते तत् सकलगुणगणविशिष्टं साकारं दिव्यमङ्गलविग्रहविशिष्टम् इत्यादिरूपेण बहुत्र उपपादितत्वात् तस्य निरसनार्थम् अत्र प्रयासः न क्रियते। अतः आत्मा वा इदमेक एव अग्र आसीदित्यनेन सिद्धान्तमथितः अयं परमात्मा दिव्यमङ्गलविग्रहः परमपुरुषः सगुणः साकारः विशिष्टरूपेण एकभावेन विद्यमानः एव आसीत् इत्येवं रूपेण सिद्धं भवति। विशिष्टः आसीत् अतः स्वस्मिन् विद्यमानं विशेषणरूपेण विद्यमानमेव सः विस्तारयति स एव प्रपञ्चः। स्वस्मिन् विद्यमानमपि न विस्तारयति तर्हि प्रपञ्चः इति कथं भवति? प्रपञ्चः पञ्चः विस्तारः इत्येव अर्थः प्रपञ्चशब्दस्य। कं विस्तारयति? स्वशरीरं विस्तारयति। यथा शिशुः उत्पन्नः शरीरेण विस्तृतो भूत्वा देहरूपेण भूत्वा युवा भूत्वा प्रौढो भवति सत्यं खलु। अनन्तरं शीर्णो भूत्वा जरां प्राप्य विशीर्णो भूत्वा सूक्ष्मो भूत्वा भस्मतां गच्छति लयो भवति। एवं एषः अपि परमपुरुषस्य कृपया विस्तारं प्राप्य प्रपञ्चरूपेण अवस्थाय अनन्तरं पुनः स्वकर्मानुगुणं सर्वं भुक्त्वा कारणे लीनो भवति। अतः यथा परमपुरुषः नित्यः तथा जीवोऽपि नित्यः। यथा परमपुरुषः नित्यः तथा प्रकृतिः सूक्ष्मा प्रकृतिः भूतसूक्ष्मरूपेण अपि तदपि नित्यमेव।
स्वस्य अनाद्य विद्या कर्म वासना संबंधात् अनाद्य विद्या कर्म वासना संबंधात् परमपुरुषस्य कृपया एषः विस्तारं प्राप्नोति। तदुपपादयितुमेव आत्मा वा इदमेक एव अग्रासीत् नान्यत् किञ्चन विशत् स ईक्षत लोकान् सृजत। सः लोकानां सृष्टिं कुर्याम् इत्येवं रूपेण सङ्कल्पं करोति। सङ्कल्पमपि किमर्थं करोति इति चेत् अस्मदुपरि कृपाविशेषेण करोति। एतेषां कृते एकः सदवकाशः देयः। एतेषां कृते विस्तारं प्राप्य किञ्चित् स्वकीयं प्रारब्धं कर्मादिकं यद् वर्तते तत्सर्वं भोक्तुम् अवकाशः देयः। तदानीमेव एते कर्मणा पूर्णरूपेण रहिताः भवन्ति। तद्भोगः अपि एतेषां कृते भवेत्। स्वयं नियमनं करोति परमया कृपया। अनन्तरं स्वकर्मभोग अनन्तरं एते परमपुरुषस्य अनुग्रहेणैव उपासनादिबलेन परमपुरुषः स्वयं स्वकीयं रूपं एतेषां कृते दर्शयति। एते पश्यन्ति, साक्षात्कुर्वन्ति। साक्षात्कृत भगवत्स्वरूपाः इमे मुक्ताः भवन्ति। अन्यथा मुक्तेः अवकाशः एव नास्ति। अतः एतेषां जीवानां कृते सदवकाशप्रदानार्थमेव प्रपञ्चरूपेण विस्तारं प्राप्नोति। सः आत्मा ईक्षत ऐक्षत सङ्कल्पमकुरुत सङ्कल्पितवान्। पश्यतु, ऐक्षत सङ्कल्पितवान् किमिति? लोकान् उसृजा इति सृजै इति सृजा सृजै इति लोकस्य सृष्टिं करवाणि इति सङ्कल्पम् अकरोत्। स इमान् सङ्कल्पम् अकरोत् चेत् कार्यतत्परः। स इमान् लोकान् असृजत। इमान् लोकान् बहुवचनप्रयोगः। भूर्भुवः स्वः महर्जनस्तपः सातल वितल सुतल रसातल तलातल महातल पाद 14 भुवनं खलु। 14 लोकान् इमान् लोकान् असृजत। कथम्? अम्भो मरीचिर्मरमापः अधोऽम्भः दिवन्त्यो प्रतिष्ठा अन्तरिक्षं मरीचयः पृथिवीवरः या अधस्तात् ता आवः। इति तां सृष्टिप्रक्रियां जगत्सृष्टिक्रमम् उपपादयति। तदग्रे आलोकयामः। आत्मा वा इदमेक एवाग्रासीत् नान्यत् किञ्चन विशत् स ईक्षत लोकान् सृजात्